श्रीगुरुभ्यो नमः। हरिः ॐ। अस्य श्रीललितात्रिशतीस्तोत्रमहामन्त्रस्य भगवान् हयग्रीव ऋषिः, अनुष्टुप् छन्दः, श्रीललितामहाभट्टारिका देवता, ऐं बीजम्, सौः शक्तिः, क्लीं कीलकम्। श्रीजगदम्बा प्रीत्यर्थे पारायणे विनियोगः। ध्यानम्। अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरीम् वन्दे। हयग्रीव उवाच। ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषघ्नी करुणामृतसागरा कदम्बकाननावासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटी सौरभ्यकल्लोलितककुत्तटा कलिदोषहरा कञ्जलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा चैकाक्षर्येकानेकाक्षराकृतिः एतत्तदित्यनिर्देश्या चैकानन्दचिदाकृतिः एवमित्यागमाबोध्या चैकभक्तिमदर्चिता एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता एला सुगन्धिचिकुरा चैनःकूटविनाशिनी एकभोगा चैकरसा चैकैश्वर्यप्रदादिनी एकातपत्रसाम्राज्यप्रदा चैकान्तपूजिता एधमानप्रभा चैजदनेकजगदीश्वरी एकवीरादिसंसेव्या चैकप्राभवशालिनी ईकाररूपा चेषित्री चेप्सितार्थप्रदायिनी ईदृगित्यभिनिर्देश्या चेश्वरत्वविधायिनी ईशानादिब्रह्ममयी चेषित्वाद्यष्टसिद्धिदा ईक्षित्रीक्षणसृष्टाण्डकोटिरीश्वरवल्लभा ईडिता चेश्वरार्धाङ्गशरीरेशाधिदेवता ईश्वरप्रेरणकरी चेशताण्डवसाक्षिणी ईश्वरोत्सङ्गनिलया चेति बाधा विनाशिनी ईहा विरहिता चेष शक्तिरीषत्स्मितानना लकाररूपा ललिता लक्ष्मीवाणी निषेविता लाकिनी ललनारूपा लसद्दाडिमपाटला ललन्तिकालसत्फाला ललाटनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्यण्डनादिका लक्ष्यार्था लक्षणागम्या लब्धकामालतातनुः ललामराजदलिका लम्बिमुक्तालताञ्चिता लम्बोदरप्रसूर्लभ्या लज्जाढ्यालयवर्जिता ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीं पदप्रिया ह्रीङ्कारबीजा ह्रीङ्कारमन्त्रा ह्रीङ्कारलक्षणा ह्रीङ्कारजपसुप्रीता ह्रीं मती ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा ह्रीङ्कारवाच्या ह्रीङ्कारपूज्या ह्रीङ्कारपीठिका। ह्रीङ्कारवेद्या ह्रीङ्कारचिन्त्या ह्रीं ह्रीं शरीरिणी। हकाररूपा हलधृक्पूजिता हरिणेक्षणा। हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता। हजारूढा सेविताङ्घ्रिर्हजमेधसमर्चिता। हर्यक्षवाहना हंसवाहना हतदानवा। हत्यादिपापशमनी हरिदश्वादिसेविता। हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना। हरिद्रा कुङ्कुमादिग्धा हर्यश्वाद्यमरार्चिता। हरिकेशसखी हादिविद्या हालामदालसा। सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला। सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातनी। सर्वानवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी। सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी। सर्वाधारा सर्वगता सर्वावगुणवर्जिता। सर्वारुणा सर्वमाता सर्वभूषणभूषिता। ककारार्था कालहन्त्री कामेशी कामितार्थदा। कामसञ्जीविनी कल्या कठिनस्तनमण्डला। करभोरुः कलानाथमुखी कचजिताम्बुदा। कटाक्षस्यन्दिकरुणा कपालिप्राणनायिका। कारुण्यविग्रहा कान्ता कान्तिधूतजपावलिः। कलालापा कम्बुकण्ठीकरनिर्जितपल्लवा। कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता। हकारार्था हंसगतिर्हाटकाभरणोज्ज्वला। हारहारिकुचा भोगा हाकिनी हल्यवर्जिता। हरित्पतिसमाराध्या हठात्कारहतासुरा। हर्षप्रदा हविर्भोक्त्री हार्दसन्तमसापहा। हल्लीसलास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी। हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी। हा हा हू हू मुखस्तुत्या हानिवृद्धिविवर्जिता। हय्यङ्गवीनहृदया हरिगोपारुणांशुका। लकाराख्या लता पूज्या लयस्थित्युद्भवेश्वरी। लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता। लङ्घ्येतराज्ञा लावण्यशालिनी लघुसिद्धिता। लाक्षारससवर्णाभा लक्ष्मणाग्रजपूजिता। लभ्येतरा लब्धभक्तिसुलभा लाङ्गलायुधा। लग्नचामरहस्तश्री शारदा परिवीजिता। लज्जापदसमाराध्या लम्पटालकुलेश्वरी। लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः। ह्रीङ्कारिणी ह्रीङ्काराद्या ह्रीं मध्या ह्रीं शिखामणिः। ह्रीङ्कारकुण्डाग्निशिखा ह्रीङ्कारशशिचन्द्रिका। ह्रीङ्कारभास्कररुचिर्ह्रीङ्काराम्भोदचञ्चला। ह्रीङ्कारकन्दाङ्कुरिका ह्रीङ्कारैकपरायणा। ह्रीङ्कारदीर्घिका हंसी ह्रीङ्कारोद्यानकेकिनी। ह्रीङ्कारारण्यहरिणी ह्रीङ्काराबालवल्लरी। ह्रीङ्कारपञ्जरशुकी ह्रीङ्काराङ्गणदीपिका। ह्रीङ्कारकन्दरासिंही ह्रीङ्काराम्भोजभृङ्गिका। ह्रीङ्कारसुमनो माध्वी ह्रीङ्कारतरुमञ्जरी। सकाराख्या समरसा सकलागमसंस्तुता। सर्ववेदान्ततात्पर्यभूमिः सदसदाश्रया। सकला सच्चिदानन्दा साध्या सद्गतिदादिनी। सनकादिमुनिध्येया सदाशिवकुटुम्बिनी। सकलाधिष्ठानरूपा सत्यरूपा समाकृतिः। सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता। सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा। ककारिणी काव्यलोला कामेश्वरमनोहरा। कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी। कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा। कामेश्वरप्रणयिनी कामेश्वरविलासिनी। कामेश्वरतपःसिद्धिः कामेश्वरमनःप्रिया। कामेश्वरप्राणनाथा कामेश्वरविमोहिनी। कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी। कामेश्वराह्लादकरी कामेश्वरमहेश्वरी। कामेश्वरी कामकोटिनिलया काङ्क्षितार्थदा। लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता। लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा। लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः। लब्धवृद्धिर्लब्धलीला लब्धयौवनशालिनी। लब्धातिशयसर्वाङ्गसौन्दर्या लब्धविभ्रमा। लब्धरागा लब्धपतिर्लब्धनानागमस्थितिः। लब्धभोगा लब्धसुखा लब्धहर्षाभिपूरिता। ह्रीङ्कारमूर्तिर्ह्रीङ्कारसौधशृङ्गकपोतिका। ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा। ह्रीङ्कारमणिदीपार्चिर्ह्रीङ्कारतरुशारिका। ह्रीङ्कारपेटकमणिर्ह्रीङ्कारादर्शबिम्बिता। ह्रीङ्कारकोशासिलता ह्रीङ्कारास्थाननर्तकी। ह्रीङ्कारशुक्तिका मुक्ता मणिर्ह्रीङ्कारबोधिता। ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिका। ह्रीङ्कारवेदोपनिषद्ध्रीङ्काराध्वरदक्षिणा। ह्रीङ्कारनन्दना रामनवकल्पकवल्लरी। ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा। ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। अस्य श्रीललितात्रिशतीस्तोत्रमहामन्त्रस्य भगवान् हयग्रीव ऋषिः, अनुष्टुप् छन्दः, श्रीललितामहाभट्टारिका देवता, ऐं बीजम्, सौः शक्तिः, क्लीं कीलकम्। श्रीजगदम्बा प्रीत्यर्थे पारायणे विनियोगः। ध्यानम्। अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरीं वन्दे। हयग्रीव उवाच। ककाररूपा कल्याणी कल्याणगुणशालिनी। कल्याणशैलनिलया कमनीया कलावती। कमलाक्षी कल्मषघ्नी करुणामृतसागरा। कदम्बकाननावासा कदम्बकुसुमप्रिया। कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा। कर्पूरवीटी सौरभ्यकल्लोलितककुत्तटा। कलिदोषहरा कञ्जलोचना कम्रविग्रहा। कर्मादिसाक्षिणी कारगित्री कर्मफलप्रदा। एकाररूपा चैकाक्षर्येकानेकाक्षराकृतिः। एतत्तदित्यनिर्देश्या चैकानन्दचिदाकृतिः। एवमित्यागमाबोध्या चैकभक्तिमदर्चिता। एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता। एला सुगन्धिचिकुरा चैनःकूटविनाशिनी। एकभोगा चैकरसा चैकैश्वर्यप्रदायिनी। एकातपत्रसाम्राज्यप्रदा चैकान्तपूजिता। एधमानप्रभा चैजदनेकजगदीश्वरी। एकवीरादिसंसेव्या चैकप्राभवशालिनी। ईकाररूपा चेषित्री चेप्सितार्थप्रदायिनी। ईदृगित्यभिनिर्देश्या चेश्वरत्वविधायिनी। ईशानादिब्रह्ममयी चेषित्वाद्यष्टसिद्धिदा। ईक्षित्रीक्षणसृष्टाण्डकोटिरीश्वरवल्लभा। ईडिता चेश्वरार्धाङ्गशरीरेशाधिदेवता। ईश्वरप्रेरणकरी चेशताण्डवसाक्षिणी। ईश्वरोत्सङ्गनिलया चेति बाधा विनाशिनी। ईहा विरहिता चेश शक्तिरीषत्स्मितानना। लकाररूपा ललिता लक्ष्मी वाणी निषेविता। लाकिनी ललनारूपा लसद्दाडिमपाटला। ललन्तिकालसत्फाला ललाटनयनार्चिता। लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्यण्डनादिका। लक्ष्यार्था लक्षणागम्या लब्धकामालतातनुः। ललामराजदलिका लम्बिमुक्तालताञ्चिता। लम्बोदरप्रसूर्लभ्या लज्जाढ्यालयवर्जिता। ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीं पदप्रिया। ह्रीङ्कारबीजा ह्रीङ्कारमन्त्रा ह्रीङ्कारलक्षणा। ह्रीङ्कारजपसुप्रीता ह्रीं मती ह्रीं विभूषणा। ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा। ह्रीङ्कारवाच्या ह्रीङ्कारपूज्या ह्रीङ्कारपीठिका। ह्रीङ्कारवेद्या ह्रीङ्कारचिन्त्या ह्रीं ह्रीं शरीरिणी। हकाररूपा हलधृक्पूजिता हरिणेक्षणा। हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता। हयारूढा सेविताङ्घ्रिर्हयमेधसमर्चिता। हर्यक्षवाहना हंसवाहना हतदानवा। हत्यादिपापशमनी हरिदश्वादिसेविता। हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना। हरिद्राकुङ्कुमादिग्धा हर्यश्वाद्यमरार्चिता। हरिकेशसखीहादिविद्या हालामदालसा। सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला। सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातनी। सर्वानवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी। सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी। सर्वाधारा सर्वगता सर्वावगुणवर्जिता। सर्वारुणा सर्वमाता सर्वभूषणभूषिता। ककारार्था कालहन्त्री कामेशी कामितार्थदा। कामसञ्जीविनी कल्या कठिनस्तनमण्डला। करभोरुः कलानाथमुखी कचजिताम्बुदा। कटाक्षस्यन्ति करुणा कपालि प्राणनायिका। कारुण्यविग्रहा कान्ता कान्तिधूतजपावलिः। कलालापा कम्बुकण्ठीकरनिर्जितपल्लवा। कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता। हकारार्था हंसगतिर्हाटकाभरणोज्ज्वला। हारहारिकुचा भोगा हाकिनी हल्यवर्जिता। हरित्पतिसमाराध्या हठात्कारहतासुरा। हर्षप्रदाह विर्भोक्त्री हार्दसन्तमसापहा। हल्लीसलास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी। हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी। हा हा हू हू मुखस्तुत्या हानिवृद्धिविवर्जिता। हय्यङ्गवीनहृदया हरिगोपारुणांशुका। लकाराख्या लता पूज्या लयस्थित्युद्भवेश्वरी। लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता। लङ्घ्येतराज्ञा लावण्यशालिनी लघुसिद्धिता। लाक्षारससवर्णाभा लक्ष्मणाग्रजपूजिता। लभ्येतरा लब्धभक्तिसुलभा लाङ्गलायुधा। लग्नचामरहस्तश्री शारदा परिवीजिता। लज्जापदसमाराध्या लम्पटालकुलेश्वरी। लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः। ह्रीङ्कारिणी ह्रीङ्काराद्या ह्रीं मध्या ह्रीं शिखामणिः। ह्रीङ्कारकुण्डाग्निशिखा ह्रीङ्कारशशिचन्द्रिका। ह्रीङ्कारभास्कररुचिर्ह्रीङ्काराम्भोदचञ्चला। ह्रीङ्कारकन्दाङ्कुरिका ह्रीङ्कारैकपरायणा। ह्रीङ्कारदीर्घिका हंसी ह्रीङ्कारोद्यानकेकिनी। ह्रीङ्कारारण्यहरिणी ह्रीङ्काराबालवल्लरी। ह्रीङ्कारपञ्जरशुकी ह्रीङ्काराङ्गणदीपिका। ह्रीङ्कारकन्दरासिंही ह्रीङ्काराम्भोजभृङ्गिका। ह्रीङ्कारसुमनोमाध्वी ह्रीङ्कारतरुमञ्जरी। सकाराख्या समरसा सकलागमसंस्तुता। सर्ववेदान्ततात्पर्यभूमिः सदसदाश्रया। सकला सच्चिदानन्दा साध्या सद्गतिदादिनी। सनकादिमुनिध्येया सदाशिवकुटुम्बिनी। सकलाधिष्ठानरूपा सत्यरूपा समाकृतिः। सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता। सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा। ककारिणी काव्यलोला कामेश्वरमनोहरा। कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी। कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा। कामेश्वरप्रणयिनी कामेश्वरविलासिनी। कामेश्वरतपःसिद्धिः कामेश्वरमनःप्रिया। कामेश्वरप्राणनाथा कामेश्वरविमोहिनी। कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी। कामेश्वराह्लादकरी कामेश्वरमहेश्वरी। कामेश्वरी कामकोटिनिलया काङ्क्षितार्थदा। लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता। लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा। लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः। लब्धवृद्धिर्लब्धलीला लब्धयौवनशालिनी। लब्धातिशयसर्वाङ्गसौन्दर्या लब्धविभ्रमा। लब्धरागा लब्धपतिर्लब्धनानागमस्थितिः। लब्धभोगा लब्धसुखा लब्धहर्षाभिपूरिता। ह्रीङ्कारमूर्तिर्ह्रीङ्कारसौधशृङ्गकपोतिका। ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा। ह्रीङ्कारमणिदीपार्चिर्ह्रीङ्कारतरुशारिका। ह्रीङ्कारपेटकमणिर्ह्रीङ्कारादर्शबिम्बिता। ह्रीङ्कारकोशासिलता ह्रीङ्कारास्थाननर्तकी। ह्रीङ्कारशुक्तिकामुक्ता मणिर्ह्रीङ्कारबोधिता। ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिका। ह्रीङ्कारवेदोपनिषद्ध्रीङ्काराध्वरदक्षिणा। ह्रीङ्कारनन्दना रामनवकल्पकवल्लरी। ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा। ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। अस्य श्रीललितात्रिशतीस्तोत्रमहामन्त्रस्य भगवान् हयग्रीवऋषिः, अनुष्टुप् छन्दः, श्रीललितामहाभट्टारिका देवता, ऐं बीजम्, सौः शक्तिः, क्लीं कीलकम्, श्रीजगदम्बा प्रीत्यर्थे पारायणे विनियोगः। ध्यानम्। अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरीं वन्दे। हयग्रीव उवाच। ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषघ्नी करुणामृतसागरा कदम्बकाननावासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटी सौरभ्यकल्लोलितककुप्तटा कलिदोषहरा कञ्जलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारगित्री कर्मफलप्रदा एकाररूपा चैकाक्षर्येकानेकाक्षराकृतिः एतत्तदित्यनिर्देश्या चैकानन्दचिदाकृतिः एवमित्यागमा बोध्या चैकभक्तिमदर्चिता। एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता। एला सुगन्धिचिकुरा चैनःकूटविनाशिनी। एकभोगा चैकरसा चैकैश्वर्यप्रदायिनी। एकातपत्रसाम्राज्यप्रदा चैकान्तपूजिता। एधमानप्रभा चैजदनेकजगदीश्वरी। एकवीरादिसंसेव्या चैकप्राभवशालिनी। ईकाररूपा चेषित्री चेप्सितार्थप्रदायिनी। ईदृगित्यभिनिर्देश्या चेश्वरत्वविधायिनी। ईशानादिब्रह्ममयी चेषित्वाद्यष्टसिद्धिदा। ईक्षित्रीक्षणसृष्टाण्डकोटिरीश्वरवल्लभा। ईडिता चेश्वरार्धाङ्गशरीरेशाधिदेवता। ईश्वरप्रेरणकरी चेशताण्डवसाक्षिणी। ईश्वरोत्सङ्गनिलया चेति बाधा विनाशिनी। ईहा विरहिता चेष शक्तिरीषत्स्मितानना। लकाररूपा ललिता लक्ष्मीवाणी निषेविता। लाकिनी ललनारूपा लसद्दाडिमपाटला। ललन्तिकालसत्फाला ललाटनयनार्चिता। लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्यण्डनादिका। लक्ष्यार्था लक्षणागम्या लब्धकामालतातनुः। ललामराजदलिका लम्बिमुक्तालताञ्चिता। लम्बोदरप्रसूर्लभ्या लज्जाढ्यालयवर्जिता। ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीं पदप्रिया। ह्रीङ्कारबीजा ह्रीङ्कारमन्त्रा ह्रीङ्कारलक्षणा। ह्रीङ्कारजपसुप्रीता ह्रीं मती ह्रीं विभूषणा। ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा। ह्रीङ्कारवाच्या ह्रीङ्कारपूज्या ह्रीङ्कारपीठिका। ह्रीङ्कारवेद्या ह्रीङ्कारचिन्त्या ह्रीं ह्रीं शरीरिणी। हकाररूपा हलधृक्पूजिता हरिणेक्षणा। हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता। हजारूढा सेविताङ्घ्रिर्हयमेधसमर्चिता। हर्यक्षवाहना हंसवाहना हतदानवा। हत्यादिपापशमनी हरिदश्वादिसेविता। हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना। हरिद्रा कुङ्कुमादिग्धा हर्यश्वाद्यमरार्चिता। हरिकेशसखीहादिविद्या हालामदालसा। सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला। सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातनी। सर्वानवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी। सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी। सर्वाधारा सर्वगता सर्वावगुणवर्जिता। सर्वारुणा सर्वमाता सर्वभूषणभूषिता। ककारार्था कालहन्त्री कामेशी कामितार्थदा। कामसञ्जीविनी कल्या कठिनस्तनमण्डला। करभोरुः कलानाथमुखी कचजिताम्बुदा। कटाक्षस्यन्दिकरुणा कपालिप्राणनायिका। कारुण्यविग्रहा कान्ता कान्तिधूतजपावलिः। कलालापा कम्बुकण्ठीकरनिर्जितपल्लवा। कल्पवल्ली समभुजा कस्तूरीतिलकाञ्चिता। हकारार्था हंसगतिर्हाटकाभरणोज्ज्वला। हारहारिकुचा भोगा हाकिनी हल्यवर्जिता। हरित्पतिसमाराध्या हठात्कारहतासुरा। हर्षप्रदाह विर्भोक्त्री हार्दसन्तमसापहा। हल्लीसलास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी। हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी। हा हा हू हू मुखस्तुत्या हानिवृद्धिविवर्जिता। हय्यङ्गवीन हृदया हरिगोपारुणांशुका। लकाराख्या लता पूज्या लयस्थित्युद्भवेश्वरी। लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता। लङ्घ्येतराज्ञा लावण्यशालिनी लघुसिद्धिदा। लाक्षारससवर्णाभा लक्ष्मणाग्रजपूजिता। लभ्येतरा लब्धभक्तिसुलभा लाङ्गलायुधा। लग्नचामरहस्तश्री शारदा परिवीजिता। लज्जापदसमाराध्या लम्पटालकुलेश्वरी। लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः। ह्रीङ्कारिणी ह्रीङ्काराद्या ह्रीं मध्या ह्रीं शिखामणिः। ह्रीङ्कारकुण्डाग्निशिखा ह्रीङ्कारशशिचन्द्रिका। ह्रीङ्कारभास्कररुचिर्ह्रीङ्काराम्भोदचञ्चला। ह्रीङ्कारकन्दाङ्कुरिका ह्रीङ्कारैकपरायणा। ह्रीङ्कारदीर्घिका हंसी ह्रीङ्कारोद्यानकेकिनी। ह्रीङ्कारारण्यहरिणी ह्रीङ्काराबालवल्लरी। ह्रीङ्कारपञ्जरशुकी ह्रीङ्काराङ्गणदीपिका। ह्रीङ्कारकन्दरासिंही ह्रीङ्काराम्भोजभृङ्गिका। ह्रीङ्कारसुमनोमाध्वी ह्रीङ्कारतरुमञ्जरी। सकाराख्या समरसा सकलागमसंस्तुता। सर्ववेदान्ततात्पर्यभूमिः सदसदाश्रया। सकला सच्चिदानन्दा साध्या सद्गतिदादिनी। सनकादिमुनिध्येया सदाशिवकुटुम्बिनी। सकलाधिष्ठानरूपा सत्यरूपा समाकृतिः। सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता। सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा। ककारिणी काव्यलोला कामेश्वरमनोहरा। कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी। कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा। कामेश्वरप्रणयिनी कामेश्वरविलासिनी। कामेश्वरतपःसिद्धिः कामेश्वरमनःप्रिया। कामेश्वरप्राणनाथा कामेश्वरविमोहिनी। कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी। कामेश्वराह्लादकरी कामेश्वरमहेश्वरी। कामेश्वरी कामकोटिनिलया काङ्क्षितार्थदा। लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता। लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा। लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः। लब्धवृद्धिर्लब्धलीला लब्धयौवनशालिनी। लब्धातिशयसर्वाङ्गसौन्दर्या लब्धविभ्रमा। लब्धरागा लब्धपतिर्लब्धनानागमस्थितिः। लब्धभोगा लब्धसुखा लब्धहर्षाभिपूरिता। ह्रीङ्कारमूर्तिर्ह्रीङ्कारसौधशृङ्गकपोतिका। ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा। ह्रीङ्कारमणिदीपार्चिर्ह्रीङ्कारतरुशारिका। ह्रीङ्कारपेटकमणिर्ह्रीङ्कारादर्शबिम्बिता। ह्रीङ्कारकोशासिलता ह्रीङ्कारास्थाननर्तकी। ह्रीङ्कारशुक्तिका मुक्ता मणिर्ह्रीङ्कारबोधिता। ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिका। ह्रीङ्कारवेदोपनिषद्ध्रीङ्काराध्वरदक्षिणा। ह्रीङ्कारनन्दना रामनवकल्पकवल्लरी। ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा। ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।